श्रीनारायण उवाच राधा रासेश्वरी रासवासिनी रसिकेश्वरी कृष्णप्राणादिका कृष्णप्रिया कृष्णस्वरूपिणी कृष्णवामाङ्गसम्भूता परमानन्दरूपिणी कृष्णा वृन्दावनी वृन्दावनविनोदिनी चन्द्रावली चन्द्रकान्ता शरश्चन्द्रप्रभानना नामान्येतानि साराणि तेषामभ्यन्तराणि च राधेत्येवं च संसिद्धिदौ राकारो दानवाचकः स्वयं निर्वाणदात्री या स राधा परिकीर्तिता रासेश्वरस्य पत्नीयं तेन रासेश्वरी स्मृता रासे च वासो यस्याश्च तेन सा रासवासिनी सर्वासां रसिकानां च देवी नामीश्वरी परा प्रवदन्ति पुरा सन्तस्तेन तां रसिकेश्वरीं प्राणादिका प्रेयसी सा कृष्णस्य परमात्मनः कृष्णप्राणादिका सा च कृष्णेन परिकीर्तिता कृष्णस्याति प्रिया कान्ता कृष्णो वास्याः प्रियः सदा सर्वैर्दैव गुणैरुक्ता तेन कृष्णप्रिया स्मृत्वा कृष्णरूपं सन्निधातुं या शक्ता चावलीलया सर्वाशैः कृष्णसदृशी तेन कृष्णस्वरूपिणी वामाङ्गाधैर्देन कृष्णस्य या सम्भूतपरा सती कृष्णा वामाङ्गसम्भूता तेन कृष्णेन कीर्तिता परमानन्दराशिश्च स्वयं मूर्तिमती सती श्रुतिभिः कीर्तिता तेन परमानन्दरूपिणी कृष्णिमोक्षार्थवचनो च एवोत्कृष्टवाचकः आकरो दातृवचनस्तेन कृष्णा प्रकीर्तिता अस्ति वृन्दावनं यस्यास्तेन वृन्दावनी स्मृता वृन्दावनस्याति देवी तेन वात प्रकीर्तिता सङ्गः सखीनां वृन्दः स्यादकारोऽप्यस्ति वाचकः सखिवृद्धोऽस्ति दस्याश्च सा वृन्दा परिकीर्तिता वृन्दावने विनोदश्च सोऽस्यास्ति च तत्र वै वेदा वदन्ति तां तेन वृन्दावनविनोदिनीं नखचन्द्रावली वक्त्रचन्द्रोऽस्ति यत्र सन्ततं तेन चन्द्रावली सा च कृष्णेन परिकीर्तिता कान्तिरस्ति चन्द्रतुल्या सदा यस्या दिवानिशं सा चन्द्रकान्ता हर्षेण हरिणा परिकीर्तिता सरश्चन्द्रप्रभा यस्याश्च नाननेऽस्ति दिवानिशं मुनिना कीर्तिता तेन शरश्चन्द्रप्रभानना इदं षोडशनाम मोक्तमर्थव्याख्यानसंयुतं नारायणेन यद्यन्तं ब्रह्मणे नाभिपङ्कजे ब्रह्माणा च पुरा दत्तं धर्माय जनकाय मे धर्मेण कृपया दत्तं मह्यमादित्यपर्वणि पुष्करे च महातीर्थे पुण्याहे देवसंसदि इदं स्तोत्रं महापुण्यं तुभ्यं दत्तं मया मुने निन्दकाय वैष्णवाय न दातव्यं महामुने यावज्जीवमिदं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः राधा माधवयोः पादपद्मे भक्तिर्भवेदिः अन्ते लभेत्तयोर्दास्यं शशस्त्वसहचरो भवेत् अनिमादिकसिद्धिं च सम्प्राप्य नित्यविग्रहं व्रतदानोपवासैश्च सर्वैः नियमपूर्वकैः चतुर्णा चैवं वेदानां पाठैः सर्वार्थसंयुतैः सर्वेषां यज्ञतीर्थानां करणैर्विधिबोधितैः प्रदक्षिणेन भूमेश्च कृत्स्नाया एव सप्तदा शरणागतरक्षायां ज्ञानं ज्ञानदानतः देवानां वैष्णवानां च दर्शनेनापि यत्फलं तदेव स्तोत्रपाठस्य कलां नार्हति षोडशीं स्तोत्रस्यास्य प्रभावेन जीवन्मुक्तो भवेन्नरः।